लोगस्स उज्जो अगरे धम्मतित्थयरे जिणे अरिहन्ते कित्तैषं चौविशम्पि केवलि उषभम् अजियं च वन्दे अभिनन्दनम च सुमयिम च पौमप्पहं सुपासम जिणम् च चन्दपहं वन्दे सुविहिं च पुदन्तं सियल सिज्जंस वासुपुज्यं च विमलमणन्तं च जिणम् धम्मम् सन्तिं च वन्दामि कुन्थुम अरं च मल्लिं वन्दे मुनिसु वयं नमि जिणम् च वन्दामि रिठनेमिं पासं तः वदमाणं च एवं मये अभित्थ्वा विहूय रयमला पहिणजर्मणा चौविशम्पि जिण्वरा तिथयरा मे पश्यन्तु कित्तीय वन्दीय महिया जे एलोगस्य उत्तमा सिद्धा आरुग्य बोहिलाभं समाहि वरमुत्तमं दिन्तु चन्देषु अहियं अहियम्पयासैरा सागरवर गम्भीरा सिद्धा सिद्धिं मम दिशन्तु